चतुर्थम् गायत्र्यष्टोत्तरम् ॐ श्रीगायत्र्यै नमः ॐ तरुणादित्यसङ्काशाय नमः ॐ सहस्रनयनोज्ज्वलाय नमः ॐ विचित्रमाल्याभरणाय नमः ॐ तुहिनाचलवासिन्ये नमः ॐ निप्रत्ययविशेषज्ञायै नमः ॐ यन्त्राकृतिविराजितायै नमः ॐ भद्रपादप्रियायै नमः ॐ गोविन्दपदगामिन्यै नमः ॐ देवर्षिगणसंस्तुत्यायै नमः ॐ वनमालाविभूषितायै नमः ॐ स्यन्दनोत्तमसंस्थानाय नमः ॐ दीर्घजयूतनिस्वनाय नमः ॐ मत्तमातङ्गगमनायै नमः ॐ हिरण्यकमलासनायै नमः ॐ धीजनाधारनिरतायै नमः ॐ योगिन्यै नमः ॐ योगधारिण्यै नमः ॐ नटननाट्यैकनिरतायै नमः ॐ प्रणवाद्यक्षरात्मिकायै नमः ॐ चोरचारक्रियासक्ताय नमः ॐ दारिद्र्यच्छेदकारिण्यै नमः ॐ यादवेन्द्रकुलोद्भूतायै नमः ॐ तुरीयपथकामिन्यै नमः ॐ गायत्र्यै नमः ॐ गोमत्यै नमः ॐ गङ्गाय नमः ॐ गौतमय नमः ॐ गरुडासनाय नमः ॐ गेजगानप्रियाय नमः ॐ गौर्य नमः ॐ गोविन्दपदपूजिताय नमः ॐ गन्धर्वनगराकाराय नमः ॐ गौरवर्णाय नमः ॐ गणेश्वर्यै नमः ॐ गदाश्रयाय नमः ॐ गुणवत्यै नमः ॐ गह्वर्यय नमः ॐ गणपूजिताय नमः ॐ गुणत्रयसमायुक्ताय नमः ॐ गुणत्रयविवर्जिता यय नमः ॐ गुहावासाय नमः ॐ गुणाधाराय नमः ॐ गुह्याय नमः ॐ गन्धर्वरूपिण्यै नमः ॐ गार्ग्यप्रियाय नमः ॐ गुरुपदाय नमः ॐ गुह्यलिङ्गाङ्गधारिण्यै नमः ॐ सावित्रियै नमः ॐ सूर्यतनयायै नमः ॐ सुषुम्नाडिभेदिन्यै नमः ॐ सुप्रकाशायै नमः ॐ सुखासीनायै नमः ॐ सुमत्यै नमः ॐ सुरपूजितायै नमः ॐ सुषुपत्यवस्थायै नमः ॐ सुधत्यै नमः ॐ सुन्दर्यै नमः ॐ सागराम्बरायै नमः ॐ सुधांशुबिम्बवदनाय नमः ॐ सुस्तन्यै नमः ॐ सुविलोचनायै नमः ॐ सीतायै नमः ॐ सर्वाश्रयायै नमः ॐ सन्ध्याय नमः ॐ सफलायै नमः ॐ सुखदायिन्यै नमः ॐ सुभ्रुवे नमः ॐ सुनासायै नमः ॐ शुश्रोण्यै नमः ॐ संसारार्णवतारिण्यै नमः ॐ सामगानप्रियायै नमः ॐ साध्व्यै नमः ॐ सर्वाभरणभूषिताय नमः ॐ वैष्णव्यै नमः ॐ विमलाकारायै नमः ॐ महेन्द्रय नमः ॐ मन्त्ररूपिण्यै नमः ॐ महालक्ष्म्यै नमः ॐ महासिद्ध्यै नमः ॐ महामायायै नमः ॐ महेश्वर्यै नमः ॐ मोहिन्यै नमः ॐ मदनाकारायै नमः ॐ मधुसूदनचोदितायै नमः ॐ मीनाक्ष्यै नमः ॐ मधुरावासाय नमः ॐ नागेन्द्रतनयाजय नमः ॐ उमाजय नमः ॐ त्रिविक्रमपदाक्रान्ताजय नमः ॐ त्रिस्वराजय नमः ॐ त्रिविलोचनायै नमः ॐ सूर्यमण्डलमध्यस्थायै नमः ॐ चन्द्रमण्डलसंस्थितायै नमः ॐ वह्निमण्डलमध्यस्थाय नमः ॐ वायुमण्डलमध्यस्थायै नमः ॐ व्योममण्डलमध्यस्थाय नमः ॐ चक्रिण्यै नमः ॐ चक्ररूपिण्यै नमः ॐ कालचक्रवितानस्थाय नमः ॐ चन्द्रमण्डलदर्पणाय नमः ॐ ज्योत्स्नातपानुलिप्ताङ्ग्यै नमः ॐ महामारुदवीजितायै नमः ॐ सर्वमन्त्राश्रयाय नमः ॐ धेनवे नमः ॐ पापघ्न्यै नमः ॐ परमेश्वर्यै नमः इति गायत्री अष्टोत्तरम् सम्पूर्णम्